वैदेशिकमङ्गलम् श्रीमान् वेङ्कटनाथार्य कवितार्किक केसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदाकृति श्रीमल्लक्ष्मणयोगीन्द्रसिद्धान्तविजयध्वजं विश्वामित्रकुलोद्भूतं कृतार्यमहं भजे सर्वतन्त्रस्वतन्त्राय सिंहाय कविवादिनां वेदान्ताचार्यवर्याय वेङ्कटेशाय मङ्गलं नभस्यमाशिश्रोणाय अवतीर्णाय सूरये विश्वामित्रान्वयायास्तु वेङ्कटेशाय मङ्गलं पिता यस्यानन्तसूरिः पुण्डरीकाक्षयज्ञनः पौत्रो यस्तनयस्तोतारम्भायास्तस्य मङ्गलम् वेङ्कटेशावतारोऽयं तद्दण्टां श्रोतवा भवेत् यतीन्द्रां श्रोतवेत्येवं पितर्यायास्तु मङ्गलम् श्रीभाष्यकारः पन्तानम् आत्मनादर्शितं पुनः उद्धर्तुमागतो नूनम् इत्युक्तायास्तु मङ्गलम् यो बाल्ये वरदार्यस्य प्राचार्यस्य परां दयाम् अवाप्य वृद्धिं गमितः तस्मै योग्याय मङ्गलम् रामानुजार्यादात्रेयान् मातुलात् सकलाः कलाः अवाप विंशद्यब्धेयस्तस्मै प्राज्ञाय मङ्गलम् श्रुतप्रकाशिका भूमौ येनादौ परिरक्षिता प्रवर्तिता च पात्रेषु तस्मै श्रेष्ठाय मङ्गलम् सांस्कृतिभिर्द्राविडीभिः बह्वीविकृतिभिर्जनान् न समुज्जीवयामास तस्मै सेव्याय मङ्गलम् यः कृतं वरद यह्यातिलाभपूजासु विमुखो वैष्णवे जने क्रयणीयदशां प्राप्तः तस्मै भव्याय मङ्गलम् अस्मादेव मया सर्वं शास्त्रमग्राहिणान्यतः तस्मै वेङ्कटनाथाय भवनाथाय मङ्गलम् पित्रे ब्रह्मोपदेष्ट्रे मे गुरवे दैवताय च प्राप्याय प्रापकायास्तु वेङ्कटेशाय मङ्गलम् यकृदं वरदारेण वेदान्ताचार्यमङ्गलम् आशास्तेऽनुदिनं सोऽपि भवेन्मङ्गलभाजनं भाद्रपदमासगतविष्णुविमलर्क्ष्य वेङ्कटमहीरपतितीर्थदिनभूते प्रादुरभवज्जगति दैत्यरिपुगण्टा कवितार्किकमृगेन्द्रगुरुमूर्त्या सशङ्कचक्रलञ्चन सदूर्धपुण्ड्रमण्डितः सकण्ठलग्नसत्त्वलस्य नृगपद्ममालिकः सुतान्तरीयसुतरीययज्ञसूत्रशोभितः ममावि अस्तु मानसे गुरुस्य वेङ्कटेश्वरः अनन्तसूरिसूनवे अभिनन्द्यमानवैभवात् दिगन्तवारिहंसचक्रकालमेघदेशिकात् उपात सर्वशासनाय हन्तवर्षविंशतौ पुनः पुनर्नमस्क्रियास्तु वेङ्कटेशसूरये कवितार्किककलभव्रजकबलिकृतसिंहं कमलापतिकर्णारसपरिवर्तितबोधं यतिनायकपदपङ्कजयुगलीपरतन्त्रं भजमानसबुधवेङ्कटपतिदेशिकमणिशं कलये सततं कर्णजलरिं करुणाविषयं कमलाधिपतेः कलिवैरिषडारिवचोरस्कं कवितार्किककेसरिसूरिगुरुं गुरुवादिहंसम्बुधाचार्यशिष्ये जनभक्तिना यतीन्द्रप्रिया स्युः यतीन्द्रप्रिया विष्णुकारुण्यदूराः कुतो मुक्तिवार्ता हिताद्रग्विदाना भेदे सञ्जातकेदे मुनिजनवचने प्राप्तनित्यावमाने संकीर्णे सर्ववर्णे सति तदनुगुणे निष्प्रमाणे पुराणे मायावादे समोदे कलिकलिशवशाच्चून्यवादे विवादे धर्मत्राणाय यो भूत् स जयति भगवान् विष्णुघण्टावतारः वादिद्विपशिरोभङ्ग पञ्चाननपराक्रमः श्रीमान् वेङ्कटनाथाय चिरं विजयताम्भुवि कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।
श्रीमते निगमान्त महादेशिकाय नमः।